पद्मभवम् वसिष्ठम् शक्तिम् च तद्गोत्रपराशरम् च व्यासम् शुकम् गौडपदम् महान्तम् गोविन्दयोगीन्द्रमतास्य शिष्यम् श्रीशङ्कराचार्यमतास्य पद्मा पादम् च हस्तामलकञ्चशिष्यम् तन्त्रोटकम् वार्तिककारमन्या अस्मद्गुरुम् सन्ततमानतोऽस्मि श्रुतिस्मृतिपुराणानाम् आलयम् करुणालयम् नमामि भगवत्पादम् शङ्करम् लोकशङ्करम् शङ्करम् शङ्कराचार्यम् केशवम् बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तो पुनः पुनः यद्वारे लीलानिकपरिषत् सिद्धिम् विदत्ते विषम् श्रीमश्रीलसितम् जगद्गुरुपदम् नत्वात्मा वृत्तिम् गतः लोकज्ञानपयोधिपठनदुरम् श्रीशङ्करम् शर्मणम् विश्वामित्रम् च अमरम् च ब्रह्मण्य श्रीऋषिम् ध्यायामि ज्योतिर्मयम् आवाहनम् समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आसनम् समर्पयामि श्रीगुरुचरणकमलेभ्यो